ओ श्रीमहादेवीस्तोत्रं जयन्ती काली, भद्रकाली कबालिनी दुर्गाक्षमा शिवादात्री स्वाहासदा नमास्तु दे मधुकैडभविद्रावी विधातृवरदे नमः देहि जयं देहि यशो देहि दुशो जहि महिषासुरनित्रिवरदेहि दे जयं देहि यशो देहि दुशो जहि वन्दिधान्द्रियुगे देवी सर्वसौभाग्यदायिनि धूवं देहि जयं देहि यशो देहि दुशो जहि धूम्रलोचनदर्भग्नि पिधातृवरदे नमः

चण्डिके तुरिताबहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिगे व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिगे सततं ये त्वां अर्चयन्तिह भक्तिदा रूपं देहि जयं देहि यशो देहि द्युशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्युषो जहि विदेहि द्विषतां नाशं विदेहि बलमुच्चगे रूपं देहि जयं देहि यशो देहि द्युषो जहि विदेहि देवि कल्याणं विदेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि देहिद्विशो जहि विद्यावन्दं यशस्वन्दं लक्ष्मीवन्दं च मां रूपं देहि जयं देहि यशो देहि देहिद्विशोजहि प्रचण्डदैत्यदर्पग्नि चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि देहिद्विशोजहि चतुर्भुजे चतुर्वक्त्रसंस्कृते परमेश्वरि रूपं देहि जयं देहि यशो देहिद्विषो जहि कृष्णेन संस्तुते देवि शशभक्त्या त्वमम्बिके रूपं देहि जयं देहि यशो देहिद्विषो जहि हिमाचलसुदानादपूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहिद्विषो जहि

ुशो जहि देवि देहि जयं देहिशो देहिद्विषो पत्नीं मनोरमां देवि मनोवृतानुसारिणीं तारिणीं दुर्गसंसार सागरस्य पुलोद्भवां पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे

श्रीमहादेवे नमः अस्य श्रीकीलकस्तोत्रमहामन्त्रस्य विशुद्धज्ञानर्षि अनुष्टुच्छन्द श्रीचण्डिकादेवता क्लां बीजं क्लीं शक्ति प्लूं कीलकं श्रीचण्डिकाप्रसादसिद्ध्यर्थे जभे विनियोगः इत्यादि ्यासा ऋषिवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतन्त्रिणामभिकीलकं सोऽ मम वाप्नोति तदतं जप तत्परा सिद्ध्यन्दुच्चाडनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रोन्नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरा कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसा समाप्तिर्न च पुण्यस्य सर्वमेव कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहिता ददादि हृदिगृह्णादि ज्ञान्यथेषा प्रसितेति इत्थं जूबेण कीलेना महातेवेन कीलितम् यो निष्कीलां विधायेनम् नित्यं जपति संशोडाम् ससित्त सग्नं सोभि केन्द्रवो जायதே न चैवापडस्तस्य भयम् क्वापि जायते नाब मृत्वविषं मृदो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वेद ह्यकुर्वा नो विनश्यति तदो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधै सौभाग्यादि च यत्किञ्चित् दृश्यते लननाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् क्षणैस्तु जप्यमानेऽस्मिन् स्तोत्रे संवत्तिरुच्यते भवत्येव समग्राभि तद प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदा शत्रुहानि परो मोक्ष स्तूयते स न किं जनै इति देवी कीलकस्तोत्रं समाप्तम् ओ श्रीमहादेवी नमा ॐ श्रीमहादेव्यै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे नमः विश्वेश्वरीं जगद्धत्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णु अतुलां तेजसप्रभो

जगत् त्वयैतत् पाल्यते देवी त्वमस्यन्दे च सर्वथा विसृष्टौ सृष्टिरूपातिरूपा च पालने तदा संप्रतिरूपान्दे जगतो जगन्मये महाविद्या महामाया महामेता महास्मृति महामोहा च भगवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा त्वं स्त्रीत्वमीश्वरी त्वं प्रि त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टि त्वं शान्तिश्चान्तिरेव च खड्गिनी शूलिनी खोरा गेदिनी चक्रिणी तथा चङ्गिनी चाबिनी बाणभूषुण्डी परिखायुधा सौम्य सौम्यतराशेषा सौमेरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् वस्तु सदा सत् अखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पादा जगत। सोऽहेश्वरा विष्णुशरीरग्रहणम् अहमीशान एव च कारिदास्तेदोदस्तांक्तिमान् भवेत् सा त्वमित्थं प्रभावे स्वै उदारैर्देवि संस्तुता मोहयैदौ दुरादर्शो असुरौ मधुकैडवौ प्रबोधं च जगत्स्वामी नियतामच्युदो लघु बोधश्च प्रेदामस्य हुमेधौ महासुरौ इति रात्रिसूक्तं समाप्तम् ओ